ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे अथ देव्याः कवचम्। ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डदेवताङ्गन्या सूक्तमातरुबीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामहम्। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुनिम्। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति च अष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्त्यन्यतानि नामानि ब्रह्मणैव महात्मनाम्। अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखं भयं नहि। यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वं स्मरन्ति देवेशि रक्षसे तन्न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रिकज समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढ़ा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढ़ा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सार्ङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधा नित्यं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशिनी त्राहि मां देवी दुष्प्रेक्षे शत्रुणां भयवर्धिनीं प्राच्यं रक्षतु मामैन्द्रिय अग्नेयामग्निदेवता दक्षिणे वतु वाराही नैऋत्यं खड्गधारिणी प्रतीच्यं वारुणी रक्षेत् वायव्यां मृगवाहिनीम् उदिच्यं पातु कौमारी ऐश्वर्यं शूलधारिणीं ऊर्ध्वं ब्रह्माणि मे रक्षे ततस्ताद्वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डा सबवाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षे दुमामृध्निं व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षते यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोद्वारवासिनी कपालौ कालिका रक्षे कपोलौ कालिका रक्षेत् कर्णमूले तु शङ्करी नासिकायं सुगन्धा च उत्तरोष्टे च चर्चिका अधरे चामृतकला जिह्वायं च सरस्वती दन्तान् रक्षतु कौमारी कंठदेशे तु चण्डिका घण्टिकं चित्रघण्टा च महामाया च तालुके कामाक्षि चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायं भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा वही कंठे नलिकं नलकूवरी स्कन्धयो खड्गिनी रक्षेत् बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलिषु च नखांचुलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी महा मनः शोक विनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पुतना कामिका मेढ्रङ्गुदे महिषवाहिनीं कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जंघे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंहीं च पादपृष्ठे तु तैजसी पादांगुलिषु श्रीरक्षेत् पदाधस्थलवासिनी नखन्द्रष्टा कराली च केशंश्चोर्वोर्ध्वकेशिनी रोमोकूपेषु कौबेरी त्वचं भागीश्वरी तथा रक्तमज्जावसा मंसनस्ति मेदांसि पार्वती यंत्राणि कालरात्रिश्च पितं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूड़ामणिस्तथा ज्वालामुखी नखज्वालामभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छायं छत्रेश्वरी तथा
अहंकारं मनोबुद्धिं रक्षन्मे धर्मधारिणीम् प्राणापानो तथा व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणान् कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च जोगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयुरक्षतु वाराहि धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणीं गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीं निर्वार्ज्यं रक्षतु भैरवीं पंथानं सुपथा रक्षेन्मागं क्षेमकरी तथा राजद्वारे महालक्ष्मी विजय सर्वतः स्थितां रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनीं पदमेकं न गच्छेतु यदि शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामे स्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रदेतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्ये स्वपराजितः जीवेत् वर्षशतं साग्रमपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लुता विस्फोटकादयः स्थावरं जङ्गमं चैवं कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकां सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्ष गन्धर्वराक्षसां ब्रह्मराक्षसवेताळः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनातस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजवृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते स शैलवनकाननं तावतिष्ठति मेदिन्यं सन्ततिः पुत्रपौत्रिकीं देहान्ते परमं स्थानं यत् सुरेरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते। ओम जय जय दिव्यः कवचं श्रीजगदम्बार्पणमस्तु। अथर्गलास्तोत्रम्। ओम अस्य श्री अर्गला स्तोत्र मंत्रस्य विष्णुर्षिः अनुष्टुप् छन्दः श्री महालक्ष्मीर्देवता श्री जगदम्बा प्रीत्यये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ओम नमः चण्डिकायै। मार्कण्डेय उवाच ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते मधुकैटभ विद्रा विविधातृवरदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि शुम्भस्यैव निशुम्भस्य द्रुम्राक्षस्य च मर्दिनीं रूपं देहि जयं देहि यशो देहि दिशो जहि वन्दिताङ्घ्रिजुगे देवी सर्वसौभाग्यदायिनीं रूपं देहि जयं देहि यशो देहि दिशो जहिं अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहिं नतेभ्य सर्वथा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहिं तुभेद्भ्यो भक्तिपूर्वं तां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहिं चण्डिके सततं जेतामर्चन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि दिशो जहिं देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जहिं विधेहि द्विशतं नाशं विधेहि बलमुच्चकै रूपं देहि जयं देहि यशो देहि दिशो जहिं विधेहि देवी कल्याणं विधेहि परमाश्रियं रूपं देहि जयं देहि यशो देहि दिशो जहि सुरासुरशिरोरत्न निर्घुण्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि दिशो जहि
प्रचंड दैत्य दर्पघ्ने चंडिके प्रणताय मे रूपम देहि जयं देहि यशो देहि दिशो जहि चतुर्भुजे चतुर्भक्त संस्तुते परमेश्वरी रूपम देहि जयं देहि यशो देहि दिशो जहि कृष्णेन संस्तुते देवी स्वभक्ता सदाम्बिके रूपम देहि जयं देहि यशो देहि दिशो जहि हिमाचल सुतानाथ संस्तुते परमेश्वरी रूपम देहि जयं देहि यशो देहि दिशो जहि इंद्राणीपति सद्भाव पूजिते परमेश्वरी रूपम देहि जयं देहि यशो देहि दिशो जहि देवी प्रचंड दोर्दंड दैत्य दर्प विनाशिनी रूपम देहि जयं देहि यशो देहि दिशो जहि देवी भक्त जनोद्दाम दत्तानंदोदयंबिके रूपम देहि जयं देहि यशो देहि दिशो जहि पत्नीं मनोरमां देहि मनोभृतानुसारिणीं तारिणीं दुर्ग संसार सागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती संख्या वरमाप्नोति संपदाम् ओम जय जय दिव्यार्गला स्तोत्रम श्री जगदम्बार्पणमस्तु। अथ कीलकम् ओम अस्य श्री कीलक मंत्रस्य शिव ऋषिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ओम नमः चंडिकायै। मार्कंडेय उवाच ओम विशुद्ध ज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेय प्राप्ति निमित्ताय नमः सोमार्धधारिणीं सर्वमेतद्विजानीयान् मन्त्राणमभिकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतं देवी स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारस समाप्तेर्न च पुण्यस्य तां यथा वन्यन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः। कृष्णाया वा चतुर्दश्यामष्टम्या वा समाहितः ददाति प्रतिगुण्याति नान्येत्येषा प्रसीदति इत्थेन रूपेण कीलेन महादेवेन कीलितं यो निष्कीलं विधायन्यं नित्यजम्पति संस्फुटं ससिद्ध सगणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यतस्तस्य भयं क्वापि अजायते नापमृत्युवशं याति मृत्यो मुख्यमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्बाण विनश्यति ततो ज्ञात्यैव सम्पन्नमिदं प्रारभ्यते बुधैः। सौभाग्यादि च तत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं शुभं सन्यस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पतिरुच्यते भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षः स्तूयते सा न किञ्जनै। ओम जय जय दिव्या कीलक स्तोत्रम श्री जगदम्बार्पणमस्तु। अथ प्रथमोऽध्यायः विनियोगः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्ति शक रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेद स्वरूपं श्री महाकाली प्रीत्यर्थे प्रथमचरित्र जपे विनियोगः। ध्यानम् ओम खड्गं चक्रगदेषु चापपरिघञ्चूलं भुशुण्डीं शिरः शङ्खं सन्दधति करेस्त्रिनयनं सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकं सेवे महाकालिकं जामस्तोत स्वपिते हरो कमलजो हन्तुं मधुकैटभम्। ओम नमः चण्डिकायै। ओम ऐं मार्कण्डेय उवाच सावर्णी सूर्यतनयो जो मनुकथ्यतेष्टमहं
निशामय तदुत्पत्तिं विस्तारात् गततो मम महामायानुभावेन यथा मन्वन्तराधीपः स बभूव महाभाग सावर्णिस्तनयो रवे स्वारोचिते स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवं सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि वैरसन् बभूवुः शत्रवो भूपाकुला विध्वंसिनस्तदा तस्य तरद्भवद्युद्धमतिप्रबलदण्डिनः न्यून्यैरपि सत्यर्युद्धे कुला विध्वंसेर्विर्जितः ततः स्वपुरमायातो निजदेशाधिभवत् आक्रान्तः स महाभागस्तस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टे दुर्बलस्य दुरात्मभिः कोशबलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतः सम्यं स भूपतिम् एकाकी हयमारुह्य जगाम गहनं वनं सत्तत्राश्रमद्राक्षिद्विजवज्यस्य मेधसं प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं ततो कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत् तदा तत्र मत्मत्पाकृष्टचेतनः मत्पूर्वे पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृतेस्तशरद्वृत्ते धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिव संजातं कान् भोगानुपलप्स्यते जे मामानुगता नित्यं प्रसादधनभोर्जने अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभूतम् असम्यगव्ययशीलेस्तकुर्भिः सततं वयं सञ्चितस्वति दुःखेन क्षयं कोश गमिष्यति एतच्चान्यच्च तत्सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभाभ्यासे वैश्यमेकं ददर्शसं सपृष्टस्तेन कव्यं कस्तुम्भो हेतुश्च गमनेत्रकः शशोको इव कस्मार्तं दुर्मना इव लक्ष्यसे इत्याकर्णं वचस्तस्य भूपते प्रणयोदितं प्रत्युवाच शतं वश्य प्रस्ययावनतो नृपं वैश्य उवाच समार्धेर्नाम वश्योमुत्पन्नो धनिनाङ्कुले पुत्रदारे निरस्तश्च धनलोभाद साधुभिः विहीनश्च धनेर्दारे पुत्रेरादाय मेधुनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं नैवेद्मि पुत्राणां कुशलाकुशलात्मिकं प्रवृत्तिं स्वजनानां च दारणं चात्र संस्थितं किं तेषां गृहे क्षेममक्षेमं किं साम्प्रतं कथं ते किं सद्वृत्ता दुर्वृतां किनु मे सुताहं राजोवाच ऋर्जेर्निरप्तो भावाल्लुब्धो पुत्रदाराभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसम् वैश्योवाच एवमेतद् यथा प्राह भवान् स्मद्गतं वच किं करोमि न बध्नाति मम निष्ठुरतां मनः जयि संस्ताज्य पितृस्नेहं धनलुब्धेर्निराकृतं पतिस्वजन हार्दिं च हार्दित्येष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्य च जायते करोमि किं जन्न मनस्तेष्वप्रीतिस्तु सुनिष्ठुरम् मार्कण्डेयोवाच ततस्तु सहितो विप्रं तं मुनिसमुपस्थितो समाधेर्नाम वैश्यस्व सचत्पार्थिव सत्तमहं कृत्वा तु त्वयि यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथा काश्चिच्चक्रतुर्वैश्य पार्थिवो राजोवाच भगवंस्त्वमाहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय जन्मे मनस सचिताय ततं विना मम त्वं गतराज्यस्य राज्यङ्गे स्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतनु मुनिसत्तमम् अयं च निकृतः पुत्रेर्दारे भृत्यस्तथोज्झितः स्वजनेन च संस्तक्तस्तेषु हार्दि तथाप्यति
एवमेष तथाहं च दाभ्यप्यत्यन्तदुःखितो दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसो ततः किमेतन्मम महाभागजन्मोहो ज्ञानिनोरपि ममास्य च भवेत्तिस्सा विवेकान्धस्य मूढतां ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तुर्विषये गोचरे विषयश्च महाभागजाति चैव पृथक् पृथक् दिबान्धा प्राणिनः केचिदत्रा बन्धा तथा परे केचिद्दिवा तथा रात्रो प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किन्तु ते न हि केवलं जतो हि ज्ञानिनं सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणं जत्तेषं मृगपक्षिणं मनुष्याणं च जत्तेषं तुल्यमन्य तथोभयोः ज्ञाने पति सति पश्येतान् पतंगाञ्छावचञ्चसु कणमुख्या द्रुतोन्मान्मोहात् पीड्यमानानपि क्षुधां मानुषा मानुजव्याघ्रं साभिलाषाः स्तुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातितः महामाया प्रभावेण संसारस्थितिकारिणां तन्नात्र विस्मयकार्य जोग निद्रा जगत्पते महामाया हरेश्चैसात् तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रजच्छति तया विसृजते विश्वं जगते तच्चक्राचरं शेषा प्रसन्ना वरदा नृणं भवति मुक्ते सा विद्या परमा मुक्ते हेतुभूता सनातनी संसारबंध हेतुश्च शेव सर्वेश्वरेश्वरी राजोवाच भगवान् का हि सा देवी महामायेति जङ् ब्रवीति कथमुत्पन्ना सा कर्मा शाश्च किं द्विजं यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं स्तोतुमिच्छामि ततो ब्रह्मविदंबरा ऋषिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थं माविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रं यदा विष्णुर्जगतेर्कार्णव्यकृते अस्तिर्यशेषमभवत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरो घोरो विख्यातो मधुकैटभौ विष्णुकर्णमलोद्भूतो हन्तु ब्रह्माण्डमुद्यतो शनाभिकमले विष्णु स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरोच्चोग्रो प्रसुप्तं च जनार्दनं तुष्टावजोगनिद्रं तामेकाग्रहृदयस्थितः विबोधनार्थाय हरे हरिनेत्रकृतालयं विश्वेश्वरीं जगद्धात्रीं सिद्धिस्थिति संहारकारिणीं निद्रां भगवती विष्णुरतुलां तेजस प्रभुः ब्रह्मोवाच तं स्वहातं सदातं हि वषट्कार स्मरात्मिका सुधात्मक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यजानुचार्य विशेषतत्त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयेतदार्ज्यते विश्वं त्वयेतत्सृज्यते जगत् त्वयेतत्पाल्यते देवी तमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतस्य जगन्मये महाविद्या महामाया महामेध महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणोत्तर विभाविनी कालरात्रिर्महारात्रि मोहरात्रिश्च दारुणां त्वं श्री त्वमीश्वरी त्वं ह्रीं त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टि तथा तुष्टि त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभूषण्डी परुघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुंदरी परा पराण परमा त्वमेव परमेश्वरी यत्किंचित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य जा शक्ति सा त्वं किं त्वसे तदा जया त्वया जगत् सृष्टा जगत्व्याप्त्यति जो जगत् शोपि निद्रापसंनीतः कस्त्वं स्तोतुमिहेश्वरः विष्णु शरीरग्रहणमहमीशान एव च कारितास्ते जतस्तस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावै स्वरुद्धारैर्देवी संस्तुतां
मोहयतु दुराधसावसुरो मधुकैटभं प्रबोधं च जगत्स्वामीन् यतामच्युतो लघुं बोधश्चक्रियतामस्य हन्तु मे तु महासूरो ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसां विष्णोर्प्रबोधनार्थाय निहन्तु मधुकैटभौ नेत्रास्य नासिका बाहुहृदयेभ्यस्तथो रसः निर्गम्य दर्शने तस्योतस्थो ब्रह्मण्यो व्यक्तजन्मनः उत्तष्टौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेहि शयनात् तत्तच्छदृशे तच्छतौ मधुकैटभ दुरात्मानमतिवीर्य पराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माण्डजनित्योद्यमेउ समुत्थाय ततस्ताभ्यं जुजुधे भगवान् हरि पंचवर्षसहस्राणि बाहुप्रहारणो विभुः तावप्यति बलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरस्मत्तो ब्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम बद्ध्याबुभावपि किमन्येन वरेन्नत्र एतावद्धि मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमोपमयं जगत् विलोक्य ताभ्यागदितो भगवान् कमलेक्षणम् अवाङ्जहिन जत्रोर्भिसलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदाभृतां कृत्वा चक्रेण विवैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्य दिव्यास्तु भूयं शृणु वदामि ते ऐं ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभो नाम प्रथमो श्री जगदम्बार्पणमस्तु। अथ द्वितीयोऽध्यायः विनियोगः। ओम मध्यमचरित्रस्य विष्णुर्षिः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकंभरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। ध्यानम् ओम अक्षस्रकपरशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकं दण्डं शक्तिमसीं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्ते प्रसन्नाननं सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभुद्युद्धं पूर्णस्मद्दशतं पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भूर्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र जत्रेश गरुडध्वजौ यथावृतं तयोस्तद्वह्नि वन्महिषासुरचेष्टितं त्रिदशः कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स्वयमेवाधितिष्ठति सर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मनाम् एतद्वः कथितं सर्वमरारे विचेष्टितं शरणं व प्रपन्नास्मो वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनं चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽधिकोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तचैक्यं समगच्छतम् अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुप्तेश्वरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र ते तत्तेज सर्वदेव शरीरजम् एकस्तं तदद्भुन्नारी व्याप्तलोकत्रयं दिशां जदभुच्छाम्भवं तेजस्तेनाजायत तन्मुखं यम्येन च भवन् केशव बहवो विष्णुतेजसाम् सौम्येन स्तनयोर्जुग्मं
मध्यं चन्द्रेण चाभवत् वारुणेन च जङ्घोरुनितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्यर्कतेजसा वसूनां च कराङ्गुल्य कौबेरेण च नासिकां तस्यास्तु दन्ता सम्भूता प्रजापत्येन तेजसा नन त्रितयं जज्ञे तथा पावक तेजसा भ्रुवो सन्ध्योर्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवां ततः समस्तदेवानां तेजोराशि समुद्भवां तां विलोक्य मुदं प्रामुरमरा महिषार्दितां शूलं शूलाद् विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुप्यद्य स्वचक्रतः शङ्खं च वरुणं शक्ति ददौ तस्यै हुतासनं मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्र समुप्याद्य कुलिशादमराधीपं ददौ तस्यै सहस्राख्यो घण्टा मैरावदाद् गजात् कालदण्डाद् जमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चख्यमालं ददौ ब्रह्माकमण्डलं समस्तरोमकूपेषु निजरस्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्मं च निर्मलं क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरो विमलौ तद्वद् गैर्वेयकर्मनुत्तमम् अंगुलीयकरात्नानि समस्तां स्वंगुलिषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च तञ्चनम् अम्लान पङ्कजाङ्माला शिरोशूरसि चापराम् अदधज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सुरया पानपात्रं धनाधीपं शेषश्च सर्वनागेशो महामुनिविभूषितं नागहरं ददौ तस्य दत्तेजः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधस्तथा सन्मानिता ननादोच्चे षट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कुष्णमापुरितं नभम् अमायाताति महता प्रतिशब्दो महानभूत् चुक्षुभू शकला लोका समुद्राश्च चकम्पिरे चचाळ वसुधा चेळु शकलाश्च महीधराः जयति देवाश्च तमुदा तामुजु सिंहवाहिनीं तुष्टुभुर्मुनयश्चैन्यं भक्तिनम्रात्ममूर्तयः दृष्टा समस्तं संक्षुब्ध त्रैलोक्यो ममरारयः सन्नद्धाखिलसन्न्यास्ते समुत्तस्तुरुदायुधाः आकिमे तदति क्रोधा दवास्य महिषासुरः अभ्यधावत तं शब्दमसेरसुरेर्वृता वृतः सददर्श ततो देवी व्याप्तलोकोत्रयं तिसां पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरं क्षोभिताशेष पातालं धनुर्जान्नि स्वनेन तं दिशो भुजसहस्रेण समस्ताद् व्याप्य संस्थितं ततः प्रवृते युद्धं तया देव्य सुरद्विषं शस्त्रास्त्रे बहुधा मुक्तेरादीपित दिगंतरम महिषासुरसेना निश्चिक्षुराख्य महासुर जुजुधे चामरश्चान्ये चतुरंग बलान्वित रथानमयुते षड्भिरुदाग्रख्रो महासुरयुध्यतायुधानां च सहस्रेण महाहनु पंचाशद्भिश्च नियुते रसिलोमा महासुरम् अयुतानं सते षड्भिर्भास्कलो जुजुधे रणे गजबाजी सहस्रो गर्घोरनेके परिवारितं भूतो रक्तानं कोट्या च युद्धे तस्मिन् युध्यत पीडालाख्यो युतानं च पंचाशद्भिरथायुतै जुजुधे संयुगे तत्र रथानं परिवारितम् अन्ये च तत्रायुतसो रथनागहये वृतां जुजुधु संयुगे देव्या सह तत्र महासुरा कोटि कोटि सहस्रेस्तु रथानं दन्तिनं तथा हयानं च वृतो युद्धे तत्रा भून्महिषासुर तोमरेर्भिन्दिपालैश्च शक्तिर्भिमुक्षलैस्तथा जुजुधु संयुगे देव्या खड्गे परशुपट्टिशौ केचिच्च चिक्षिपु शक्ति केचित् पाशं तथा परे देवी खड्गप्रहारेस्तु ते हतां हन्तु प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिकां लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणीम् अनायस्तानना देवी स्तूयमाना सुरश्रीभिः
मुमोचासुरदेहेषु शस्त्राणि स्त्राणि चेश्वरीं सोऽपि क्रुद्धो धृतशठो देव्या वाहनकेसरीं चचारासुरसैन्येषु वनेष्विव हुतासनः निःश्वासन्मुमुचे जाश्च युध्यमानारणेऽम्बिका त एव सद्य सम्भूता गणासहत सहस्रशं जुदुदुस्ते परशुभिर्भिन्दिपाळासि पट्टिशोः नाशयन्त सुरगणान् देवी शक्त्युपबृहिता अबाधयन्त पट्टहान् गणाशङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदाया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टासुर विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्याकर्षयत् केचिद्विधा कृतास्तीक्ष्णे खड्गपाते तथा परे विपोतिता निपातेन गदया भुवि सेरते वेमुश्चु केचिरुधिरं मुसलेन भ्रुसंहताः केचिन्निपतता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा सरोघेण कृताः केचिद्रणाजिरे सैन्यानुकारिण प्राणान्मुचुस्ति दशार्दनां केषाञ्चित् बाहवश्चिन्नाश्चिन्नग्रीवास्तथा परे शिरंसि पेतुरन्यसा मन्ये मध्ये विदारिता विचिन्न जङ्घास्त्वपरे पेतुरुभ्या महाशूरा एकबाह्वक्षिचरणा केचिद्दिवा द्विधा कृतां चिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धा जुजुद्धेर्देव्या गृहीत परमायुधा ननृतुश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कबन्धाश्चिन्न शिरसं खड्गशत्रुष्टिपाणयः तिष्ठ तिष्ठति भासान्तो देवी मन्ये महाशूरः पापिते रथनागैश्वेर सुरेश्च वसुन्धराम् अगम्या सा भवत् तत्र जत्राभूतस महारणः सुनीतोघ्घा महानद्य सद्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणं तथाम्बिका निन्येख्यं यथा वह्निस्तृणदारु महाचयम् स च सिंहमहानादमुत्सृजत् धृतकेसरः शरीरेभ्यो मरारीणां मसूनिव विचिन्नति देव्या गणेश्च तैस्तत्र कृतं युद्धं हासुरै जत्येषा तुतुसुर्देवाः पुष्पवृष्टिमुचो दिवि। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्य नाम द्वितीयो श्री जगदम्बार्पणमस्तु। अथ तृतीयोऽध्यायः ध्यानम्। ओम उद्यद्भानुसहस्रकान्तिमरुणोऽख्यो मां शिरोमालिकं रक्तालिप्तपयोधरं जपपटिं विद्यामभितिं वरं हस्तावजयैर्दधतिं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवी बद्धहिमांशुरत्नमुकुटं वन्दे रविन्दस्थिताम्। ओम ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महाशूरं सेनानिश्चिक्षुरः कोपात् जजौ जुद्धुमथाम्बिकां सदेवीं शरवर्षेण बवर्ष समरे सुरः यथा मेरुगिरे शृङ्गतोयवर्षेण तो यदा तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघान तुरगान् बाणैर्जन्तारं चैव वाजिनां चिच्छेद च धनुं सद्यो ध्वजं चाति समुच्छ्रितं बिभ्याध चैव जगात्रेषु छिन्नधन्वानमगामाशुगैः सच्छिन्नधन्वा विरतो हताशो हतसारथिम् अभ्यधावत तां देवी खड्गचर्मधरो शूरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यतिवेगवान् तस्या खड्गभूपं भुजं प्राप्य पफाळनृपनन्दन ततो जग्राशूलं स कोपादरुणलोचनः चिक्षेप च ततस्तु भद्रकाल्यं महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा
तदापत्तच्छूलं देवी शूलममुञ्चत तच्छूलं च दधातेन नीतं स च महाशूरं हते तस्मिन् महावीर्ये महिषस्य चमुत्पतौ आजगाम गजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथं देव्यास्तामम्बिका द्रुतं हुङ्कारभियतं भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरं शूलं बाणैस्तदपि साक्षिणत् ततः सिंहसमुप्यत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन जुजुधे तेनोश्चैस्त्रिदशारीणां युध्यमान्यो ततस्तोस्तु तस्मान्नागान्महीं गतौ जुजुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुप्यत्यं निपत्य च मृगारीणां करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव कराळश्च निपातितः देवी क्रुद्धा गदापाते सचूर्णयामासोद्धतं बाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रबीर्यश्च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यानिसिनाकायत् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निर्निजमक्षयम् एवं संख्यमाणे तु शशन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास्तान् गणान् कांश्चित्तुण्डप्रहारेण क्षूरोक्षेपेस्तथा परान् लाङ्गुलात्ताडितान् चान्यान् शृङ्गाभ्यं च विदारितान् वेगेन कांश्चित् परान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रथमानीकमभ्यधावत सोऽसुरः सिंहं हन्तु महादेव्यः कूपं चक्रे ततोऽम्बिकां सोऽपि कोपान् महावीर्य क्षुरक्षुर्न महीतलं शृङ्गाभ्या पर्वतानुच्चां चिक्षेप च ननाद च वेगभ्रमण विक्षुर्ना महितस्य व्यशीर्जत लाङ्गुलेनाहतश्चब्धि प्लावयामास सर्वतः धृतशृङ्गविघिन्नाश्च खण्डं खण्डं जजुर्घनाः श्वासानिलस्ता सतसो निपेतुर्नभसोच्चलाहम् इति क्रोधसमान्धात मापतन्त महाशूरं दुष्टा सा चण्डिका कोपं तद्वधाय तदाकरोत् साक्षिप्त्वा तस्य वै पाशं तं बबन्ध महाशूरं तत्याज्य महिषरूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत् सद्यो यावत्तं शाम्बिका शिरं छिन्नति तावत् पुरुषः खड्गपाणिरदृश्यतम् तत एवासु पुरुषं देवी चिच्छेदसायकैं तं खड्गचर्मणां सार्धं ततः सोऽन्भून्महागजः कर्णे च महासिंह तं च कर्षगज जगर्ज च कर्षतस्तु करं देवी खड्गेन निरत्कृतम् ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यो सचराचरं ततः क्रुद्ध जगन्नाथ चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचनां ननर्द चासुरः सोऽपि बलबीर्यमदोद्धतं विषाणाभ्य च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रति प्रहितांस्तेन चूर्णयन्ति शिरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरं देवी उवाच गर्ज गर्ज क्षणं मूढ मधुजावत् पिबाम्यहं मया त्वयि हते तैव गर्जिष्यन्त्यासु देवताः ऋषिरुवाच एवमुक्त्वा समुत्प्यत्य सारूढा तं महाशूरं पादेनाक्रम्य कण्ठे च शूलेन्येनमताडयत् ततो सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् दिव्या बीर्जेण संवृतः अर्धनिष्क्रान्त एवासु युध्यमानो महाशूरः तया महासिना देव्या शिरच्छित्वा निपातितं ततो हाहाकृतं सर्वदैत्यसैन्यं ननाश तत् प्रहर्षं च परं जग्नु सकला देवतागणाः तुष्टुभुस्त्वां सुरां देवी सह दिव्यैर्महर्षिभिः
जगुर्गन्धर्वपतयो ननृतुश्चाप्सरोगणाः। ॐ जय जय श्री मार्कण्डेय पुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरो नाम तृतीयोऽस्ति। जगदम्बार्पणमस्तु। अथ चतुर्थोऽध्यायः। ध्यानम्। ॐ कालाभ्राभं कटाक्षररिकुलभयदं मौलिबद्धेन्दुरेखं शङ्खं चक्रं कृपाणं त्रिशिखमपि करेरुद्वहन्तीं त्रिनेत्रां सिंहं स्कन्धादिरूढं त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गं जयाख्यं त्रिदश परिवृतं सेवितं सिद्धिकामयीम्। ॐ ऋषिरुवाच शक्रादय सुरगणा निहतेति विरजे तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुभु प्रणति नम्रशिरोधरांसा बाघभी प्रहर्ष पुलकोद्गमचारुदेहाः। देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्यां तामम्बिकामखिलदेवमहर्षिपूज्यं भक्त्या नतः स्मं विदधातु शुभानि सा नः। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मारश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय च शुभभयस्य मतिं करोतु। या श्री स्वयं सुकृति न भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिं श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां तं नतास्मं परिपालय देवी विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिबीर्यमक्षरक्षकारी भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु दिव्यसुरदेवगणादिकेषु हेतु समस्तजगतं त्रिगुणापि दोषे न ज्ञायसे हरिहरादिभिरप्यपाराम्। सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमं प्रकृतिस्तमाद्यां यस्या समस्तसुरता समुद्रणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहा शिवै पितृगणस्य चतुप्ति हेतुरुच्चार्जसे तमत एव जन्ये सदा च। या मुक्ति हेतुरविचिन्त्य महाव्रतात्मभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी। शब्दात्मिका सुविमलमर्गजज्जुसन्निधानं मुद्गिरथम्यपदपाठमतां च सम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतं परमार्तिहन्त्री। मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभैर भवसागर नैरसंगाम्। श्रीकैटभारि हृदये कृताधिवासा गौरी तमेव शशिमौलिकृतप्रतिष्ठा ईषत् सहा सममलं परिपूर्ण बिम्बानुकारी कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकराळमुद्यच्छशाङ्क सदृशच्छबीजन्न सद्यं प्रणान्मुच महिषस्तदतीव चित्तं केर्जीव्यते हि कुपितान्तकदर्शनेन। देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कवभवति कुलानि विज्ञातमेतदधूनैवं जतस्तमेत नितं बलं सुविपुलं महिषासुरस्य। ते सन्मता जनपदनेषु धनानि तेषं यशांसि न च सदिति धर्मवर्गः। धन्यास्त एव निभृतात्मजभृत्यदारा जेषं सदाद्भुतयदा भवति प्रसन्नां धर्माणि देवी सकलानि सदैव कर्माण्यत्यादुतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च तनो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवी तेन। दुर्गे स्मृता हरसि भीतिमशेषजन्तो
षष्ठो स्मृता मतिमतिव शुभं ददासि दारिद्र्य दुःख भयहारिणिका तदन्य सर्वोपकारकरणाय ददार्धचित्ता येर्विहते जगदुपेति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्यं दिवं प्रयान्तु मत्तेति नुन्न महितान विनिहंसि देवीं दृष्टेव किं न भवति प्रकरोति भस्मं सर्वासुरा नरीषु तत्प्रहीणोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेति साध्वीं खड्गप्रभानि करविस्फुरणे तथोग्रे शूलाग्रकान्तिनिवहेन दृशोऽसुराणां जन्मागता विलयमंसु मदिन्दुखण्डं जुज्ञाननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्ये वीर्यं च हन्तृ हृतदेव पराक्रमाणं वैरिष्वपि प्रकटितैव दया त्वयेत्थं केनोपमा भवतु तस्तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यति हारिकृत्र चित्ते कृपा समरनिष्ठुरता च दृष्ट्वा त्वयैव देवी वरदे भुवनत्रयेऽपि त्रैलोक्ये मे तदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नितादीवं रिपुगणां भयमप्यपास्तं मस्माकमन्मदसुरारी भवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टासनेन पाहि चापजान्नीसनेन च प्राच्यारक्ष्यं प्रतीच्याञ्च रक्चण्डिके रक्ष्य दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरे स्या तथेश्वरि शम्यानि जानि रूपाणि त्रैलोक्ये विचरन्ति तेजानि चत्यर्थ घोराणि ते रक्ष्यास्मात् तथा भुवं खड्गशूलगदादीनि जानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं तुतासुरेर्देवे कुसुमेर्नन्दनोद्भवै अर्चिता जगतां धात्री तथा गन्धानुलेपनै भक्त्या समस्ते स्त्रिदशैर्दिव्ये धूपेस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच बृहतं त्रिदशा सर्वे जदस्मत्तोऽभिवाञ्छितं देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते जदयं निहतं शत्रुरस्माकं महिषासुरं यदि चापि वरो देयस्तयास्माकं महेश्वरीं संस्मृता तं नो हि शेथा परमापदः जश्च मर्त्यस्तवेरेभिस्तं तुष्यत्यमलानने तस्य वित्तर्दिविभवेर्धनदारादिसम्पदां हृदये स्मत्प्रसन्ना तं भवेत्था सर्वदाम्बिके रुचिरुवाच इति प्रसादिता देवैर्जगतोर्ते तथात्मनः तथेत्युक्ता भद्रकाली बभुवान्तर्हिता नृपम् इत्येतत्कथितं भूप सम्भुता जदा पुरा देवी देवशरीरेभ्यो जगत्त्रये हितेशिणी पुनश्च गौरी देहात् सा समुद्भूता तथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व महाख्यातं यथा वक्तकथायामि ते ह्रीं ॐ जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शक्रादिस्तुतिर्नाम चतुर्थो श्री जगदम्बार्पणमस्तु। अथ पंचमोऽध्यायः विनियोगः। ओम अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वतीर्देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं श्यामवेदः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ओम घंटासुलहलानि शंखमुसले चक्रं धनुं सायकं हस्तावजयैर्दधति घनान्तबिलसच्चित्तासुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतामाधारभूता महापूर्वमात्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां सचीपतेः
त्रैलोक्ययज्ञभागाश्च हृता मदबलाश्रयात् तावेव सूर्यतं तदवधिकारं तथेन्दवं कौबेरमथ जाम्यं च चक्राते वरुणस्य च तावेव पवनार्धिं च चक्रतुवर्णिं कर्म च ततो देवा विनिद्रुता भ्रष्टराज्यपराजिताः हृताधिकारस्त्रिदशा ताभ्यं सर्वे निराकृताः महासुराभ्यं देवी संस्वय स्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथा पश्चुस्मृताखिलां भवतं नाशयिष्यामि तत्क्षणात् परमापदहम् इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्रो ततो देवी विष्णुमायं प्रतुष्टुः देवा ऊचुः नमो देव्ये महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्राय नियताः प्रणतास्मतां रुद्राय नमो नित्याय गौर्जे धात्रे नमो नमः ज्योत्स्नाय चन्द्ररूपिण्ये सुखाय सततं नमः कल्याणे प्रणता वृद्धे सिद्धे कुर्मो नमो नमः नैऋत्ये भ्रुभृतं लक्ष्मे सर्वाण्येते नमो नमः दुर्गाय दुर्गापराय साराय सर्वकारिण्ये ख्यात्ये तथैव कृष्णाय धूम्राय सततं नमः अतिसौम्यातिरौद्राय नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठाय देव्ये कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्यभ्यतिचेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु जा भूतेषु सततं तस्यै व्याप्तिदेवै नमो नमः चितिरूपेण च कृष्णमेतद् व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः तुतासुरे पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राणि भियन्तु चापदहम् जा साम्प्रतं चोद्दत्त दैत्यतापितै रश्माभिरिषा च सुरेर्नमस्यते जा च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्ति विनम्रमूर्तिभिः ऋषिरुवाचम् एवं तवादियुक्तानं देवानं तत्र पार्वती स्नातुमभ्योजयो तयो जह्नव्यं नृपनन्दनम्
सा ब्रवीतान् सुरान् शुभ्रुर्भवभिस्तुयतेऽत्र शरीरकोशतश्चा समुद्भूता ब्रवीच्छिवाम् स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृते दिव्यै समते समरेऽनुशुम्भेन पराजितै शरीरकोशाद्यतस्या पार्वत्या निःसृतात्मिका कौशिकेति समस्तेषु ततो लोकेषु गीयते तस्या विनिर्गताया तुं कृष्णाभूत् सापि पार्वतीं कालिकेति समाख्याता हिमाचलकृताश्रयां ततोऽम्बिकां परं रूपं बिभ्राणं सुमनोहरं ददर्श चण्डमुण्डश्च भृत्यो शुम्भनिशुम्भयो ताभ्याः शुम्भाय चख्याता अतीव सुमनोहरा काप्यस्ते स्त्रीमहाराज भाषयन्ति हिमाचलं नैव तादृक् क्वचिद्रूपं दृष्टं केन चिदुत्तमं ज्ञातं काप्यशो देवी गृह्यतं चासुरेश्वरम् त्रिरत्नमतिर्चार्वङ्गीं द्योतयन्ती दिशस्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुर्महर्तिं जानि रत्नानि मणयो गजास्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावत समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चे श्रवाहयः विमानं हंससंयुक्तो मेततिष्ठति तेङ्गणे रत्नभूतमिहानीतं जदासीद्वेधसोद्भूतं निधिरेश महात्पद्मः समानीतो धनेश्वरात् किञ्जल्किनिं ददौ चाब्धिर्मालामम्लानपङ्कजं छत्रं ते वारुणङ्गे काञ्चन स्रावितिष्ठति तथा यस्यन्दनवरोजः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीश त्वया हृतां पाशसलिलराज्यस्य भ्रातृस्तव परिग्रहे निशुम्भशाब्दिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससीम् एवं दत्तेन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान् गृह्यते रुचिरुवाच निशम्येति वच शुम्भ सतदा चण्डमुण्डयो प्रेषयामासु सुग्रीवं दूतं देव्या महाशूरम् इति चेति च वक्तव्या सा गत्वा वचनान्मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं तया लघु स तत्र गत्वा जत्रास्ते शैलदेशेति शोभने सा देवी तां ततः प्राह श्लक्ष्मं मधुराया गिरां दूत उवाच देवी दत्तेश्वरं शुम्भस्त्रलोक्ये परमेश्वरं दूतं प्रेषितस्तेन तत्सकाशमिहागतः अव्याहताज्ञः सर्वासु य सदा देवयोनिषु निर्जिताखिलदैत्यारिः सजदाः शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावसानुगाहं यज्ञभागानहं सर्वानुपस्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वैश्यान्यशेषतः तथैव गजरत्नं च हृत्ता देवेन्द्रवाहनं क्षीरोदमथनोद्भूतमश्वरत्नं ममामरैः उच्चे श्रवसंज्ञं तत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रोगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नं भूतं त्वं देवी लोके मन्यः महे वयं सा त्वमस्मानुपागच्छ जतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरुविक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूता शिवै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतं व्रजं ऋषिरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तः स्मिता जगौ दुर्गा भगवती भद्रा जयेदं धार्यते जगत् देवी उवाच
सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित्तयोदितं त्रैलोक्याधिपति शुम्भो निशुम्भश्चापि तदृशः किं तत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतात्मल्पबुद्धित्वात् प्रतिज्ञा जाकृता पुरा जो मां जयति संग्रामे जो मे दर्पं व्यापोहति जो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघून् दूतोवाच अवलिप्तासि मयैवं तं देवी ब्रूहि ममाग्रतः त्रैलोक्येकं पुमास्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्रीत्वमेकीकाम् इन्द्राद्या सकला देवास्तस्थूर्जेशं न संयुगे शुम्भादीनं कथं तेषं स्त्रीप्रयास्यसि सम्मुखं सा त्वं गच्छ मये वोक्ता पार्श्वं शुम्भनिशुम्भयो केशाकर्षणनिधृतगौरवामागमिष्यसि देवी उवाच एवमेतद्बली शुम्भो निशुम्भाश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे जदनो नालोचिता पुरा सत्वं गच्छ मयोक्तं ते जते तत् सर्वमादृतः तदाश्चक्ष्वा सुरेन्द्राय शशयुक्तं करोतु तत् ओम जय जय श्री मार्कंडेय पुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये देव्यादूत संवादो नाम पंचमो श्री जगदम्बार्पणमस्तु।